प्रयत्मां दद्विष्णाद्यपरं वदकं सदा पश्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यपोचाग्रवाकं तस्मिन्तते विष्णाद्यपरमं वदकं पर्यात्य अनन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते। श्रियकान्ताय कल्याणमितये नतयेर्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्मां दद्विष्णाद्यपरं वदकं सदा पश्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यपोचाग्रवाकं तस्मिन्तते विष्णाद्यपरमं वदकं पर्यात्य अनन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते। श्रियकान्ताय कल्याणमितये नतयेर्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्मां दद्विष्णाद्यपरं वदकं सदा पश्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यपोचाग्रवाकं तस्मिन्तते विष्णाद्यपरमं वदकं पर्यात्य अनन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते। श्रियकान्ताय कल्याणमितये नतयेर्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्मां दद्विष्णाद्यपरं वदकं सदा पश्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यपोचाग्रवाकं तस्मिन्तते विष्णाद्यपरमं वदकं पर्यात्य अनन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जय प्रयत्मां दद्विष्णाद्यपरं वदकं सदा पश्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यपोचाग्रवाकं तस्मिन्तते विष्णाद्यपरमं वदकं पर्यात्य अनन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते। श्रियकान्ताय कल्याणमितये नतयेर्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्मां दद्विष्णाद्यपरं वदकं सदा पश्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यपोचाग्रवाकं तस्मिन्तते विष्णाद्यपरमं वदकं पर्यात्य अनन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते। श्रियकान्ताय कल्याणमितये नतयेर्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्मां दद्विष्णाद्यपरं वदकं सदा पश्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यपोचाग्रवाकं तस्मिन्तते। विष्णाद्य परमं पदकं पर्याप्त्य अनन्तराजाय सर्वस्तोमोदिरात्तम उत्तम भवद्भवति।